गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसादनम् ॐ एतत्सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। मुखे विष्णुः कण्ठे रुद्रसमाश्रिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृता कुक्षौ तु सागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो हदर्वणः अङ्गैः सहिता सर्वे कलशाङ्कुसमाश्रिताः। ओदाननाय नमः गणाध्यक्षाय नमः विघ्नराजाय नमः विनायकाय नमः द्वैमातुराय नमः विमुखाय नमः प्रमुखाय नमः सुमुखाय नमः कृत्तिने नमः सुप्रदीपाय नमः बलाय नमः बलोतिकाय नमः भवात्मजाय नमः पुराणपुरुषाय नमः पूष्णे नमः पुष्करोत्तिष्पत्तिवारिणे नमः अग्रगण्याय नमः अग्रपूज्याय नमः शामीकरप्रभाय नमः सर्वाय नमः सर्वोपास्याय नमः सर्वकर्त्रे नमः सर्वनेत्रे नमः सर्वसिद्धिप्रदाय नमः मनस्पत्यर्परेर्दिव्यै नानाविद्यैर्संयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् श्रीमहागणाधिपतये नमो नमः। साक्षात् धूपं అది పక్కన పెట్టేసి గంట చూపించండి స్వామివారికి సాక్షాత్ ధూపమాఘ్రాపయామి అక్కడ ఉన్నటువంటి దీపం కూడా చూపించండి ప్రత్యక్ష దీపం దర్శయామి ధూపదీపానాంతరే శుద్ధ ఆచమనీయం సమర్పయామి ఇందాక ఆచమనం చేయనప్పుడు ఏదో ఒకటి చెప్పా అది ధూపదీపానాంతరే శుద్ధ ఆచమనీయం సమర్పయామి